ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। विद्यामूलं गुरुपदं ध्यानमूलं गुरुर्मूर्ति मोक्षमूलं गुरुर्वाक्यं तस्मै श्री सद्गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लां भरतरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ आधारशक्तिकमलासनायै नमः। ॐ अनन्तासनायै नमः। ॐ विमलाय नमः। ॐ कमलाय नमः। ॐ कमलासनायै नमः। ॐ पद्मासनायै नमः। ओं पृथ्वी त्वया धृता लोकान् कवित्वं लोकान् देवित्वं विष्णुवानाधातृताञ्च धारयामां नित्यं पवित्रं कुरुचाननम्। ओं ह्रहस्त्राय पट् ओं मह ओं ऐं ह्रीं ह्रीं ऐं श्रीं सौः हंसस्य वस्वहं स्वरूपनिरूपणहेतवे श्रीपरमगुरवे नमः। ओं सदानन्दाय नमः। ओं श्री सदानंद श्रीपादकां पूजयामि। ओं श्री सदानंद पाद श्रीपादकां पूजयामि। ओं ऐं ह्रीं श्रीं हौं सौः हंसस्य वस्वहं स्वरूपनिरूपणहेतवे सद्गुरवे नमः। ओं हेतवे नमः। ओं परमगुरवे नमः। ओं पूर्णानंदाय नमः। नाद श्रीपादकां पूजयामि नमः। ओं ऐं ह्रीं श्रीं ऐं सौः हंसस्य वस्वहं स्वरूपनिरूपणहेतवे श्रीपरमगुरवे नमः। ओं ओंकारानन्दनाद श्रीपादकां पूजयामि। ओं गं गुरुभ्यो नमः। ओं गं गुरुभ्यो नमः। ओं गं गणपतये नमः। ओं गं गणपतये नमः। ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ओं ओं ह्रीं श्रीं हिरण्यवर्णां हरिणीं रजतस्रजा चन्द्रां हिरण्मयी जातवेदो नमापः। ओं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषाणम् अश्वपूर्वं धर्मश्च हस्तिनाथप्रबोधिनं श्रीं देवीमुपस्महे श्रीं मा देवी दुषितां कांसोस्मृतां हिरण्यप्रकाराब्धां ज्वलन्तीं युक्तां तर्पयन्तीं पद्मे स्थितां पद्मवह्निं तामुपहवये श्रीं चन्द्राभवां चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रीं लोके देवदुष्टामुदारम् ओं तां पद्मनीं शरणम् अपद्ये शरणमहं प्रपद्ये अलक्ष्मीर्न्यस्य तां वृणे। ओं आदित्यवर्णे तपसो विजातो वनस्पतिः वृक्षोऽधिपिल्वः तस्य फलानि दन्तु फलानि तपसा नुदन्तु मायान्तरायश्च बाह्यालक्ष्मीः। ॐ आनन्दवक्षे नमः। ओं ह्रीं श्रीं आचार्याय नमः। ओं ह्रीं श्रीं आदिमध्यान्तरहिताय नमः। ओं ऐं ह्रीं श्रीं दयानिधये नमः। ओं ऐं ह्रीं श्रीं सत्यज्ञानानन्दरूपाय नमः। ओं ह्रीं श्रीं सदाचाराय नमः। ओं ह्रीं श्रीं योगयोनवे नमः। ओं ह्रीं श्रीं प्रज्ञानघनाय नमः। ओं ह्रीं श्रीं पंचकोशविलक्षणाय नमः। ओं ह्रीं श्रीं कोटिकन्दर्पसुन्दराय नमः। ओं ह्रीं श्रीं कृपावीक्षणाय नमः। ओं ह्रीं श्रीं मतनवे नमः। ओं ह्रीं श्रीं आनन्दाय नमः। ओं ह्रीं श्रीं अजाय नमः। ओं ह्रीं श्रीं इच्छानिच्छप्रहिताय नमः। ओं ह्रीं श्रीं भगवत्रे नमः। ओं ह्रीं श्रीं अद्वन्ताय नमः। ओं ह्रीं श्रीं अचिन्त्याय नमः। ओं ह्रीं श्रीं गुणज्ञविवर्जिताय नमः। ओं ह्रीं श्रीं गुहास्याय नमः। ओं ह्रीं श्रीं ज्ञातृज्ञानज्ञेयसाक्षिणे नमः। ओं ह्रीं श्रीं नरञ्जनाय नमः। ओं ह्रीं श्रीं नित्यबुद्धाय नमः। नित्यबुद्धाय नमः। ओं ह्रीं श्रीं अग्रगण्याय नमः। ओं ह्रीं श्रीं अक्षराय नमः। ओं ह्रीं श्रीं
उदासीनाय नमः ओम ह्रीं श्रीं उपदेष्टाय नमः ओम ह्रीं श्रीं अमलाय नमः ओम ह्रीं श्रीं ज्ञानदेशिकाय नमः ओम ह्रीं श्रीं तत्त्वमस्यादिवाक्यार्थदर्शनाय नमः ओम ह्रीं श्रीं तारकाय नमः ओम ह्रीं श्रीं तत्त्वबोधकाय नमः ओम ह्रीं श्रीं नित्यशुद्धाय नमः ओम ह्रीं श्रीं नित्यमुक्ताय नमः ओम ह्रीं श्रीं ज्ञानलिंगाय नमः ओम ह्रीं श्रीं स्वयं प्रकाशाय नमः ओम ह्रीं श्रीं जन्म जरा मृत्यु निवारकाय नमः ओम ह्रीं श्रीं निर्लेपाय नमः ओम ह्रीं श्रीं अद्भुतचारित्राय नमः ओम ह्रीं श्रीं अद्वेष्टे नमः ओम ह्रीं श्रीं वोद्धुरस्य नमः ओम ह्रीं श्रीं सदस्रहिताय नमः ओम ह्रीं श्रीं साधुगम्याय नमः ओम ह्रीं श्रीं सर्वात्मने नमः ओम ह्रीं श्रीं शान्ताय नमः ओम ह्रीं श्रीं निष्प्रपञ्चाय नमः ओम ह्रीं श्रीं ईश्वराणामधीशाय नमः ओम ह्रीं वेदान्तवेद्याय नमः ओम ह्रीं श्रीं षड्मूलवर्जिताय नमः ओम ह्रीं श्रीं अमृताय नमः ओम ह्रीं श्रीं अन्तर्याम्ये नमः ओम ह्रीं श्रीं अपरिच्छेदाय नमः ओम ह्रीं श्रीं सदानन्दाय नमः ओम ह्रीं श्रीं शम्ये नमः ओम ह्रीं श्रीं कैवल्यदायकाय नमः ओम ह्रीं श्रीं गुणातीताय नमः ओम ह्रीं श्रीं कालातीताय नमः ओम ह्रीं श्रीं अवस्त्रातये नमः ओम ह्रीं श्रीं अप्रमेयाय नमः ओम ह्रीं श्रीं अद्वयाय नमः ओम ह्रीं श्रीं कोटाय नमः ओम ह्रीं श्रीं ग्रन्थित्रयविमोचनाय नमः ओम ह्रीं श्रीं अचिन्त्याय नमः ओम ह्रीं श्रीं ज्ञानगम्याय नमः ओम ह्रीं श्रीं ब्रह्मानन्दाय नमः ओम ह्रीं श्रीं भवाब्धतारकाय नमः ओम ह्रीं श्रीं परात्पराय नमः ओम ह्रीं श्रीं दुराचरणाश्राय नमः ओम ह्रीं श्रीं अभास्वराय नमः ओम ह्रीं श्रीं विधिविष्णुसभाकृते नमः ओम ह्रीं श्रीं अजलक्षणाय नमः ओम ह्रीं श्रीं सदानन्दाय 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 नमः आनंदकपूर्णिदाचनं समर्पयामि श्री सीतारामचंद्र परब्रह्मणे नमः ओम गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्री सीताराम लक्ष्मण आंजनेय परब्रह्मणे नमः गुरुपादुकानन्दमेवाजनं समर्पयामि शुद्धाचरणीयं समर्पयामि हर हर महादेव शंभो शंकर రండి రామ్మా రా వెళ్ళలేదు రా కలగ దగ్గర అట్లాగే చేపట్టండి ఆ చేయికి చేయి అమ్మా తాగు फोटो लेकर వీడియో కట్ చేసేయండి వీడియో కట్ చేసేయండి ఫోటో తీయనా కట్ చేసి